अथ भावाचारस्थलम् भावयेवास्य सर्वेषाम् भाव एवास्य सर्वेषां भावाचारः प्रकीर्तितः भावाचारः प्रकीर्तितः भावो मानसचेष्टात्मा भावो मानस चेष्टात्मा परिपूर्णः शिवाश्रयः शिवाश्रयः भावनाविहितं विहितं कर्मा भावना कर्मा पावनादपि पावनम् पावनादपि पावनम् तस्माद् भावनया युक्तम् तस्मात् भावनया युक्तम् परधर्मं समाचरेत् परधर्मं समाचरेत् भावेन मनःशुद्धिः भावेन मनःशुद्धिः भावशुद्धिश्च कर्मणा भावशुद्धिश्च कर्मणा इति सञ्चिन्त्य मनसा इति सञ्चिन्त्य मनसा योगी भावं न सन्त्यजेत् योगी भावं न सन्त्यजेत् शिवभावनया सर्वम् शिवभावनया सर्वम् नित्यनैमित्य नित्यनैमित्तिकादिकम् कुर्वन्नपि महायोगी कुर्वन्नपि महायोगी गुणदोषैर्न बाध्यते गुणदोषैर्न बाध्यते अन्तःप्रकाशमानस्य अन्त प्रकाशमानस्य संवित् सूर्यस्य सन्ततम् संवित् सूर्यस्य सन्ततम् भावेन यदुपस्थानम् भावेन यदुपस्थानम् तत्सन्ध्यावन्दनं विदुः तत्सन्ध्यावन्दनं विदुः आत्मज्योतिषि सर्वेषाम् आत्मज्योतिषि सर्वेषा विषयाणां समर्पणम् विषयाणां समर्पणम् अन्तर्मुखेन भावेन अन्तर्मुखेन भावेन होमकर्मेति गीयते होमकर् ति गीयते भावयेत् सर्वकर्माणि भावयेत् सर्वकर्माणि नित्य नैमित्तिकानि च नित्य नैमित्तिकानि च शिवप्रीतिकराण्येव शिवप्रीतिकराण्येव सङ्गराहित्यसिद्धये सङ्गराहित्यसिद्धये शिवे निवेश्य सकलम् शिवे निवे सकलम् कार्यकार्यम् विवेकतः कार्यकार्यम् विवेकतः वर्तते यो महाभागः वर्तते यो महाभागः ससङ्गरहितो भवेत् ससङ्गरहितो भवेत् आत्मानमखिलं वस्तु आत्मानमखिलं वस्तु शिवमानन्दचिन्मयम् शिवमानन्दचिन्मयम् एकभावेन सततम् एकभावेन सततम् सम्पश्यन्नेव पश्यति सम्पश्यन्नेव पश्यति इति भावाचारस्थलम्